वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। गतकक्षायाम् अस्माभिः दृष्टं यत् सिंहेन साधेनु निगृहीता गुहामध्ये नीता वर्तते। अधुना यदा राजा दिलीपः तस्य सिंहस्य उपरि बाणं क्षिप्तुम् इच्छति तदा तस्य हस्तः पुरतः गच्छति, पृष्ठतः गच्छति, किन्तु he cannot move. His hand got paralyzed, it got stuck, so he cannot remove that, and that was little bit आश्चर्यजनकं दृश्यम्. It has never happened before. First time he is experienced this kind of situation. Now in a bit of time, little bit of time, what he says, Simha started speaking in Manushya Vacha. Manushya Vacha Nijagada, he started speaking. And what he said, we had seen that shloka in last class. He said, Kailasa Gauram Vrishamaru Rukshoho Padarpananugraha Puta Prustham. I will show that shloka. He says, Alam mahipala tava shramena prayuktamapyastramito vritha syat na padapon moola na shaktiram haha shilochaye murchati marutasya. Don't put efforts, nothing is going to happen. When his hand got stuck, he says, don't try to put efforts, because nothing is going to happen. Why? Because though the air, the fury of storm has a capability to uproot trees, but still it cannot do anything to mountain. In the same way, even though you are the very veera purusha, but you cannot do anything to me. Why? Because Kailasa Gauram Vrisham Aru Rukshoho पादार्पणानुग्रह पूत पृष्ठम अवेहि माम किंकरमष्टमूर्तेः कुंभोदरम नाम निकुंभ मित्रम. Who am I? He says, कैलास गौरम, कैलासवत गौरवर्णीयः अहम, कैलास गौरः, तम कैलास गौरम जानीहि अवगच्छ अवेहि. You should know me. Which kind of me? Who am I? कैलास गौरम अस्मि, कैलास गौरः अस्मि. पुनः Vrisham Arurukshoho, one who wants to climb on Vrisham अथवा Vrishabham, Nandim. Tada सह किं करोति भगवान शिवः पादार्पणानुग्रह पूत पृष्ठम यस्य पादार्पणेन मम पृष्ठः पृष्ठभागः पूतः जातः पवित्रः जातः तादृशं माम अवेहि. इतोपि कः किम् उच्यते? किंकर अष्टमूर्तेः. अष्टमूर्तेः नाम अष्टमूर्तिः भगवान शिवः. तस्य अष्टमूर्तेः किंकरं नाम सेवकं मां विद्धि. सिंह स्वस्य परिचयं ददाति. मम नाम किम् अस्ति वदति. कुंभोदरं नाम निकुंभमित्रम् अवेहि जानीहि. मां कुंभोदरम् इति जानीहि. कस्य मित्रं? निकुंभमित्रं. निकुंभस्य अहं मित्रः अस्मि. एवं भवान् जानीहि इति सिंहः मनुष्यवाण्या राज्ञानम् उक्तवान् इति अर्थः. अधुना अग्रिमः श्लोकः वस्तुतः द्रष्टव्यः. अमुं पुरः पश्यसि देवदारुं पुत्रीकृतोऽसौ वृषभध्वजेन यो हेमकुम्भस्तननिःसृतानां स्कन्दस्य मातुः पयसां रसज्ञः. अधुना पुनः अग्रे गत्वा सिंहः कुम्भोदरः वदति, पुरः अमुं देवदारुं पश्यसि खलु? डू यू सी दिस देवदारु ट्री? असौ दिस ट्री वृषभध्वजेन, वृषभः ध्वजे यस्य सः वृषभध्वजः भगवान शिवः, तेन भगवान शिवेन पुत्रीकृतः, पुत्रवत् मानितः,
कः अयं देवदारु वृक्षः तत्र वृक्षविशेषः वर्तते सः वृक्षः पुत्रीकृतः वर्तते केन भगवता शिवेन इति अर्थः इतोपि सः कंटिन्यू करोति यः वृक्षः देवदारु वृक्षः स्कंदस्य मातुः हेमकुंभस्तननिस्सृतानां पयसां रसज्ञः वर्तते he knows the taste of either milk or water. Here this is the description of tree, so we have to take rasajnyah payasam पयस इति शब्दस्य अर्थद्वयम् पयः इत्यस्य अर्थः दुग्धमपि पयः इत्यस्य अर्थः वाटर् जलमपि भवति अत्र अस्मिन् कांटेक्स्ट मध्ये अत्र किं स्वीकर्तव्यं देवदारु इति वृक्षविशेषः इति कृत्वा पयः इति शब्दस्य अर्थः जलम् इति स्वीकुर्मः चेत् अयं देवदारु वृक्षः कीदृशः अस्ति पयसां नाम जलानां रसज्ञः किन्तु कस्य जलानाम् उच्यते मातुः स्कंदस्य माता का पार्वती वर्तते खलु स्कंदस्य मातुः मीन्स वन हू इज द मदर ऑफ स्कंद हेम कुंभ स्तन निस्सृतानां हेमस्य कुंभः हेम इत्यस्य हेम मीन्स गोल्डन कुंभ मीन्स पॉट a pot which is made of gold हेमकुंभ इति उच्यते तत्र समासः द्रष्टव्यः हेमकुंभः हेम्नः क्षम्यतामः हेमस्य मया उक्तं खलु हेम्नः हेमन् इति शब्दः हेम्नः कुंभः इति तस्य अर्थः हेम्नः कुंभः हेमकुंभः हेमकुंभ स्तन निस्सृतानां अधुना अत्र किञ्चित् ज्ञातव्यं पुनः स्कंद इत्यस्मिन् पक्षे तत्र हेम इव कुंभः इति अर्थः स्वीकर्तव्यः हेमकुंभः इव स्तनौ इति स्कंदस्पक्षे फॅन लावता का जरा एक वर्ड सरलः अर्थः यः वर्तते तम् अर्थं प्रतिपादयामि अनन्तरं समासं प्रति गच्छामि पुरः नाम इन फ्रंट अमुं देवदारुं वृक्षं पश्यसि डू यू सी दिस देवदारु ट्री असौ वृषभध्वजेन पुत्रीकृतः सरलः अर्थः शिवेन पुत्रवत् मानितः वर्तते यः स्कंदस्य मातुः मीन्स व्हाट स्कंदस्य माता पार्वती मैया व्हाट इज शी यूज्ड टू डू शी यूज्ड टू यूज अ गोल्डन पॉट टू sprinkle or to give the water for Devadaru Vriksha. That is the idea. So now let's see how Mallinatha explains the shloka. He says puratah agratah saralah vartate amum devadarum pashyasi iti kaku. अत्र काकु इति शब्दः प्रयुक्तः काकु इत्यस्य अर्थः कः तत्र एका उक्ति वर्तते भिन्नकण्ठध्वनिः धीरैः काकुः इत्यभिधीयते काकु काकु इत्यस्य अर्थः किं यथा कश्चन व्यक्ति वर्तते अथवा पुरुषः विद्यार्थी वर्तते सः विद्यार्थी अभ्यासमेव न करोति तदा तस्य पिता अथवा तस्य शिक्षकः वदति अयं तु साक्षात् बृहस्पति यदा बृहस्पति इति उच्यते तदा सः नाम सत्यत्वेन सह बृहस्पति अस्ति वा न किन्तु तस्य कृते किमपि उच्यते खलु विपरीततया उच्यते अयं तु किमपि न करोति इति तात्पर्यम् इति व्यङ्ग्यार्थः उपलभ्यते तद्वत् अत्र अनेन उक्तं सिंहेन उक्तम् अमुं देवदारुं पश्यसि किल नाम अत्र तत्र देवदारुवृक्षदर्शने दर्शयितुं तात्पर्यं नास्ति वस्तुतः अयं देवदारु अस्ति खलु तस्य अहं रक्षकः अस्मि सः देवदारु तावत् महान् अस्ति तथापि तद्वत् महतः वृक्षस्य रक्षणम् अहं करोमि इति अभिप्रायः अस्तु अमुं देवदारुं पश्यसि किल इति काकु असौ देवदारुः दिस् ट्री
वृषभः ध्वजे यस्य सः तेन वृषभध्वजेन, वृषभः ध्वजे यस्य सः वृषभध्वजः इति बहुव्रीहि, तेन तेन वृषभध्वजेन नाम शिवेन पुत्रीकृतः, पुत्रीकृतः पुत्रत्वेन स्वीकृतः अस्ति। इतोपि यः देवदारुः स्कन्दस्य मातुः, स्कन्दस्य माता गौरी, तस्याः गौर्याः हेम्नः कुम्भः एव स्तनः। किञ्चित् अत्र अर्थद्वयं स्वीकर्तव्यं। प्रथमतः तस्य ब्रेस्ट इत्यस्य अर्थं स्वीकुर्वन्ति, कीदृशं तस्य कीदृशौ तस्याः स्तनौ स्तः चेत् हेमवत् इति सन्ति। हेम्नः कुम्भः एव स्तनः, तस्मात् निःसृतानां हेमकुंभ स्तन निःसृतानां पयसां नाम दुग्धस्य ज्ञाता कः? स्कंद इति एकस्मिन् पक्षे, स्कंदस् पक्षे तु अयम् अर्थः स्वीकर्तव्यः। पयसाम् अम्बूनां रसज्ञः स्वादज्ञः अयं वृक्षः अस्ति। किन्तु स्कंदस् पक्षे कथं स्वीकुर्मः विग्रहः? स्कंदस् पक्षे हेमकुंभ इव स्तनः, लाइक her breast are like hema. In this meaning, hemnah kumbah eva stanah means what? Hemnah kumbah ityukte the golden pot. That golden pot itself is a stana. Means actually that is a, she is using pot and she is watering through that pot. That's how it is called as breast. That's it. पयसाम means what? क्षीराणाम, अत्र पय इति इत्यस्य अर्थः क्षीराणाम इति, वस्तुतः स्कंदस् पक्ष क्षीर इति अर्थं स्वीकुर्मः, किन्तु देवदारु वृक्षस्य विषये तत्र क्षम्यताम्, इट्स् द दुग्धं पर्याय, राइट? हाँ, दुग्धमपि अर्थः जलमपि अर्थः, किन्तु अत्र किं स्वीकर्तव्यं? देवदारु वृक्षस्य सन्दर्भे पक्षे तत्र जलम इति अर्थः। हाँ, जलज्ञाता सः अस्ति। He knows the taste of, you know, her payah, jalam. And Kartikeya means Skanda, he knows the taste of milk, both way. Means what? Actually, she loves that tree as much as she used to love Skanda. That is the meaning. So now he is saying, do you see that tree? Who is protected, who is considered as a son by Lord Shiva? Actually, who is actually vardhitah by watering the water by Gauri. That's how we have to understand this shloka. Next श्लोक। कंडूयमानेन कटं कदाचित् वन्यद्वीपेनोन्मथिता त्वगस्य अथैनमद्रेस्तनया शुशोच सेनान्यमालीढमिवासुरास्त्रैः। एवं अत्र अर्थम् अनन्तरं प्रतिपादयामि। तात्पर्यं किम् अस्ति तत् पूर्वं वदामि। तात्पर्यम् एवम् अस्ति, अयं देवदारुः केन पालितः? साक्षात् शंकरेण तथा क्षम्यताम् गौरीवर्यया अयं पालितः वृक्षः अस्ति। अस्य कदाचित् किं भवति स्म, यदा अयं वृक्षः वर्धमानः आसीत् तदा वन्यप्राणिनः अस्मिन् वने सन्ति इति कृत्वा तत्र कदाचित् द्वीपः नाम गजः हस्ती तत्र आगच्छति स्म। सः किं करोति स्म? कण्डूयनं करोति स्म। He used to scratch whenever he wanted to, you know, do scratching. What he used to do, that gaja, that elephant used to come and crash on that tree. That's how, while scratching through his teeth or tooth, the twag means skin of this tree
used to get destroyed. That's how whenever that what skin of that tree used to get uprooted or destroyed, Parvati Maya used to feel very, sorrow. And to remove her sorrow, what Shivji ordered, Bhagwan Shivji told me that you have to protect that tree, which is protected by, which is, Vardhitah ityasya कृते आङ्ग्लशब्दः कः? Nourished. Okay. Shall we use nourished? One who was nourished by Parvati, Gauri. That tree. Now, I am ordered to protect this tree. So this is the actually meaning. Now let's see one by word by word. Kadachit. Kadachit means in some period of time. Right? Kadachit. On one occasion, katam कंडूयमानेन कटम इत्यस्य कपोलम इति अर्थः हस्ति विषये कपोलः अत्र शब्दः उपस्थितः कपोलम कंडूयमानेन कंडूयमानेन अत्र कंडूयनम इत्यस्य अर्थः भवति स्क्रैचिंग कंडूयमानेन केन वनद्वीपेन वन नाम फॉरेस्ट वाइल्ड एनिमल द्वीप मीन्स elephant, wild elephant. अस्य देवदारो वृक्षस्य त्वग उन्मथिता. The bark of the tree of Devadaru tree was destroyed. Unmathita was destroyed. Atha, that's why Adrehe Tanaya, the daughter of Adri, Himalaya Tanaya, Asurastraihi आलीढ़म सेनान्यम इव शुशोच. सेनान्यम इत्यस्य अर्थः स्कंद. When Skanda used to get wounded by the sena or missile of demons, shastra of demons, that time she used to feel sorrow, atva she used to grieve. In the same way, whenever this Devadaru Vriksha is its skin got destroyed, that time she used to grieve. That is the meaning. Let's see how Mallinatha explains. Kadachit, in some period of time, kasminshchit samaye, katam ityasya artah kapolam. Hastinah kapolah bhavati kalu. Tam kapolam kanduyamaneena, when he used to scratch, kanduyamaneena karshata. कथम अयम कंडूय इति धातु वर्तते तत्र कंडूयमान इति शब्दः कथम साधितः उच्यते कंडवादिभ्यो यक् इति सूत्रेण तत्र यक् प्रत्ययो भवति कंडूय इति रूपं ततः शानच् प्रत्ययं कृत्वा कंडूयमानः इति रूपं साध्यते. तेन कंडूयमानेन तया क्रियया वन्यद्वीपेन, one who is scratching his kapola. Kapola means that, what is that kapola is called? Temples of elephant. When that elephant used to scratch his temples on this tree, that time that tree used to get wound, we can say wounds. वन्यद्वीपेन अस्य देवदारोः त्वग् उन्मथिता. सरलम अस्ति इति कृत्वा प्रतिशब्दः न प्रदत्तः. अथ that's why अद्रेः तनया गौरी असुर अस्त्रैः आलीढम् इत्यस्य अर्थः क्षतम् wounded इति अर्थः. नाउ सेनान्य इति पदम अस्ति खलु. सेनान्य इत्यस्य कः अर्थः उच्यते सेनां नयति इति सेनानिः स्कंदः. वन हू लीड्स सेना इज कॉल्ड सेनानी अथवा स्कंदः. पार्वती नंदनः स्कंदः सेनानी इति अमरकोशः. तत्र कथम अयं सेनान्य इति रूपं कथं साधितम् इति कृत्वा वदन्ति. सत्सु द्विषद् इति एकं बृहत् सूत्रं वर्तते. तेन क्विप् प्रत्ययो भवति. क्विप् प्रत्ययेन
सेनान्य इति रूपं भवति। तं सेनान्यम् इव एनं देवदारुं शुशोच. शी यूज्ड टू ग्रीफ अबाउट देवदारु वृक्ष. देन व्हाट हैपेंड? उच्यते तदा प्रवृत्त्येव वनद्वीपानां त्रासार्तमस्मिन् अहमद्रिकुक्षौ व्यापारितः शूलभृता विधाय सिंहत्वमङ्कागतसत्त्ववृत्ति. अयमपि सरलः श्लोकः. तदा प्रवृत्ति, फ्रॉम दैट डे ऑनवर्ड्स, वनद्वीपानां, वन फॉरेस्ट, द्वीप हस्ति, तेषां हस्तीनां वाइल्ड एलिफेंट्स, राइट? सो तेषां वनद्वीपानां त्रासार्थम्, अत्र अस्माभिः गतकक्षायां चतुर्थी तत्पुरुष समासः, पंचमी तत्पुरुष समासः दृष्टः. चतुर्थी तत्पुरुष समासस्य उदाहरणं तदर्थार्थबलिहित सुखरक्षितैः इति सूत्रमासीत् खलु. तद्वदत्रापि त्रासार्थं नाम त्रासाय अर्थम् इति. त्रासाय अर्थं त्रासार्थं, टू मेक देम स्केयर, टू मेक देम स्केयर इति अर्थः. शूलभृता, शूलभृत इत्यस्य भगवान शिवः. तेन शिवभृता, तेन शिवेन, what शिवजी told, अंकागत सत्ववृत्तिः सिंहत्वं विधाय, means what? अंकारागतः इत्यस्य अर्थः भवति समीपं प्राप्ताः प्राणिनः एव वृत्तिः यस्य. those animals who come near to me, I stay upon them, means I eat them. That is my vritti. Whoever comes near to this Devadaru Vriksha, I have to eat that. So your cow, the Nandini, has come near to this tree. So this became, the cow has become my bhojanam, and you cannot do anything to protect her. That's how he is telling. Simhatvam vidhaya, he ordered me to protect her. अस्मिन् अद्रिकुक्षौ व्यापारितः अस्मि. I am appointed here in this Adrikukshi, means in the cave of this Himalaya. व्यापारितः अस्मि, I am नियुक्तः अस्मि, नियुक्तः अस्मि. तदा तदा तत्कालः इति अर्थः. तदा इत्यस्य प्रवृत्तिः आरभ्य, तदारभ्य इति वदामः खलु, तद्वत् तदा प्रवृत्तिः यस्मिन् आदिः यस्मिन् कर्मणि तत्तथा तदा प्रवृत्त्येव. फ्रॉम दैट डे ऑनवर्ड्स, दैट इज द मीनिंग. वनद्वीपानां त्रासार्थं, त्रासार्थम् इत्यस्य कः अर्थः? भयार्थम् इति अर्थः. भयार्थम्. अग्रिमः शब्दः अस्ति शूलभृता शिवेन. शूलभृत मीन्स व्हाट? बाय लॉर्ड शिव द trident what? Trident, Trishula. How to pronounce that word? Trident. The one who holds trident is called Shulabhrit. Tena Shiva Shulabhrita Shivena किम उक्तम? अंकम समीपम आगताः प्राप्ताः सत्वाः, सत्वाः नाम प्राणिनः, वृत्तिः यस्मिन् तत् अंकागत सत्व वृत्ति इति अर्थः. मीन्स व्हाट? वन which is sustained by animals which come within its reach is called ankagata sattva vritti. Now what is anka? Ankah samipah. उत्संगे चिन्ने स्थानापराधयोः इति केशवः कश्चन सः अपि कोशकारः, सः अपि एवं लिखति. अंकः नाम समीपः. समीपः, उत्संगः, चिन्ह इत्यादि अर्थाः भवन्ति. अत्र अंक इति शब्दस्य समीपागतः, अंकागतः नाम समीपम् आगत, समीपे आगतः इति अर्थः स्वीकर्तव्यः. सिंहत्वं विधाय. सिंहत्वम् इत्यस्य कः अर्थः? द फॉर्म एंड द नेचर ऑफ लायन. विधाय इत्यस्य आफ्टर बीइंग गिवन. विधाय आफ्टर बीइंग गिवन, दैट इज द मीनिंग.
सिंहत्वं विधाय अस्मिन् अद्रिकुक्षौ, अद्रिकुक्षौ इत्यस्य अर्थः इन् द केव् ऑफ दिस माउंटेन अहं व्यापारितः अस्मि। अहं व्यापारितः अस्मि नाम किम्? अहं नाम आई हैव बीन अपॉइंटेड, ऑर्डेन, नियुक्तः अस्मि। सो बहुवारम् अत्र मम नियुक्तिः जाता इति वदामः खलु, तद्वदेव अहम् अत्र व्यापारितः अस्मि। दैट इज द मीनिंग। देवदारोः रक्षणार्थं शिवाज्ञा एवम् अस्ति कि सिंहरूपधारिणा समीपागतजन्तुभोजिना सता त्वया वनगजेभ्यः अयं वृक्षः रक्षणीयः। You have to protect this tree, and whoever comes near to this tree or you in this rage, you have to eat that prani, whoever he is. That is how I am ordered. इति मत्स्वामिनः आज्ञा वर्तते इति सिंहः वदति। तदारभ्य अस्यां गुहायाम् अहं निवसामि, अहं व्यापारितः अस्मि, I stay here. Okay, now he says your cow has come near to me, so she has become a parana for me. तस्यालमेषा क्षुदितस्य तृप्त्यै प्रदिष्टकाला परमेश्वरेण उपस्थिता शोणितपारणा मे सुरद्विषश्चान्द्रमसि सुधेव। एतदपि समीचीनं वर्तते। सिंहः वदति अधुना, सः किं वदति? भोः, परमेश्वरस्य शिवस्य आज्ञया मम समीपे ये जीवाः आगच्छन्ति खलु तान् अहं भक्षयामि, भक्षयित्वा जीवामि। तथा आबहो कालात् बुभुक्षितः अहम् अस्मि खलु। मम बुभुक्षितस्य क्षुधानिवृत्त्यै परमेश्वरेण शिवेन निर्दिष्टा समया नाम पारणा वेला, उपवास छोड़ने का समय अभी आ गया है। बहुत दिनों से मैं उपवासी हूँ और भगवान शिव जी की इच्छा से अभी कोई उनकी आज्ञा से यहाँ आया है और मुझे वो खाना है, मुझे मेरा उपवास छोड़ना है, वो ऐसा बोल रहे। लेट्स सी हाउ अन्वय। परमेश्वरेण, परमेश्वरेण भगवता शिवेन प्रदिष्ट काला, अधुना प्रदिष्ट वेला वर्तते, प्रदिष्टः कालः अयं वर्तते। नाम किं? वन हुज टाइम हैज बीन डिसाइडेड, प्रदिष्ट काला। एषा एषा काउ नंदिनी अलम तृप्त्यै, तृप्त्यै अलम, इट इज इनफ, मोर देन इनफ टू गेट satisfied or gratified. क्षुदितस्य तस्य, क्षुदितः कः अस्ति अधुना? सिंहः। क्षुदितः तस्य, क्षुदितस्य तस्य, क्षुदितस्य इत्यस्य अर्थः of one who is angry, what, hungry, क्षम्यताम्, hungry, तस्य उपस्थिता, उपस्थिता has come शोणितपारणा। शोणितपारणा इत्यस्य कः अर्थः? one who is the breaking fast food in the form of शोणित इत्यस्य रक्त इति अर्थः। हौमल् कालेवर्य translates, for the gratification of me, thus situated and hungry, this feast of blood after fast, destined by the Supreme Lord for the time, this time. Therefore, coming to me is enough. Okay, just as a nectar of the moon coming as a meal is to the enemy of gods. Okay, शोणित पारणा में जाता। सुरद्विषः नाम राहुः खलु। सुरद्विषः राहुः चांद्रमसि सुधा इव पारणा संप्राप्ता इति अर्थः। अस्मिन् विषये काचित् कथा वर्तते, भवन्तः कदाचित् जानीयुः, अहं सम्यक्तया न जानामि। अस्तु, अर्थः सरलः। संजीवनीं पश्यामः। परमेश्वरेण भगवता शिवेन प्रदिष्टः नाम निर्दिष्टः, सिचुएटेड, डिसाइडेड। कालः, कालः भोजनवेला यस्याः सा, सा प्रदिष्टकाला उपस्थिता प्राप्ता। एषा गोरूपा धेनु नंदिनी शोणितपारणा रुधिरस्य व्रतान्तभोजनं
हा इति शोणितपारणा पारणा इत्यस्य व्रतान्तभोजनं पारणा शब्देन उच्यते। सुरद्विषः सुरद्विषः राहोः चन्द्रमसः इयं चान्द्रमसि सुधेव सुधा इव। यथा राहुः चान्द्रमसिं सुधां प्राप्नोति तद्वदेव कालेन सह प्राप्नोति, तद्वदेव अहमपि कालेन प्राप्तवान् इति अर्थः। कीदृशः अहं क्षुधितस्य बुभुक्षुतस्य तस्य अंकागतसत्त्ववृत्तेः मे मम सिंहस्य तृप्त्यै अलम्। No, it is sufficient. She is sufficient for my trupti. That is how he says. Okay. Now we'll see next one. Satvam nivartasva vihaya lajjam गुरोर्भवान् दर्शितत् शिष्य भक्तिः शस्त्रेण रक्षं यदशक्य रक्षं न तद्यशः शस्त्रभृतां क्षिणोति। अधुना सिंह एव वदति भवान् तु नॉट एबल टू रिमूव यूज एरो, नॉट एबल टू किल मी, सो सः त्वं निवर्तस्व, यू शैल गो बैक। That's how he is telling. Satvam, हे राजन, तादृशः सः, तादृशः कीदृशः, यस्य हस्तात् बाणः अपि न निस्सरति, तादृश यस्य hand got stuck, that kind of you are helpless, you have to go back. Nivartasva, कीदृशं, लज्जां विहाय, you should not think of shame. Because he might be thinking of, oh, I could not protect the cow of Rushi. So that kind of lajja, how shall I go and show my face to my guru? That kind of lajja he's experiencing. So Simha is telling, do not worry about that. Why? Bhavan guroho darshita shishya bhakti. He said, you have tried enough to show your guru bhakti, shishya bhakti. यद रक्षम, अत्र टाइपो वर्तते, अत्र रक्षम एवं शब्दः स्यात्। यद रक्षम शस्त्रेण अशक्य रक्षम, नाउ दिस काउ कैन नॉट बी प्रोटेक्टेड बाय योर एनी शस्त्र, शस्त्रभृताम, वन हू होल्ड्स शस्त्र इज कॉल्ड शस्त्रभृत, बाय एनी शस्त्रभृत दिस काउ कैन नॉट बी प्रोटेक्टेड। दैट्स व्हाई यू शैल गो बैक and your fame, your yashah nakshinoti will not be disgraced or will not be destroyed by this action. This is the meaning. Let's see. Mallinath says saha evam upaya shunyah iti bhavetah, shanyah na अथवा शल्यः कः शब्दः अस्ति न जाने। सह एवं सह उपाय शून्यः इति भवेत्, अत्रापि टाइपो वर्तते, अधुनैव करोमि, निमेषमेकं। कुत्र गतं तत्, अत्र कुत्रचित् आसीत् खलु, इति शून्य न, अत्र दोषः कुत्रचित् आसीत् खलु। उपाय शून्यत्वं लज्जां विहाय उपाय शून्य इतोपि एकः दर्शितः मया, रक्षम् इति कुत्र, अत्र, अधुना समीचीनं जातम्। अस्तु, सः एवम् उपाय शून्यः त्वं, यू लज्जां विहाय, द कास्टिंग ऑफ शेम निवर्तस्व, गो बैक। भवान् यू त्वं गुरोः दर्शित शिष्य भक्ति, यू आर शिष्य दर्शिता प्रकाशिता शिष्यस्य कर्तव्या भक्ति, येन सह दर्शित शिष्य भक्ति, बहुव्रीहि समास। यू हैव ट्राइड इनफ टू शो योर डिवोशन टुवर्ड्स योर आचार्य। नाउ ननु गुरुधनं विनाश्य कथं तत्समीपं गच्छेयम् इति कदाचित् भवतः मनसि विचारः स्यात्। हाउ शैल आई गो बैक? I could not protect the cow of my guru. So don't worry about that. Shastrena yadraksham.
dhanam, that dhanam which can be protected by shastra, but that this cow cannot be protected. Why? Ashakya raksham. You cannot protect her. Ashakya raksha yasya tat ashakya raksham rakshitum ashakyam iti artah. Tad raksham nashtam api shastrabhrutam yashah nakshinoti nahinasti. She, even though she is not protected by shastrabhrut, your fame is not going to destroyed. Your fame is not going to damage. इति अर्थः. So ashakyartheshu apratividhanam na doshaya. That which is ashakyam, ashakya thing, if there is not going to be any change, so it cannot damage your fame, your kirti. That is the meaning of this shloka. So now this is just he is speaking. He is trying to take an exam of Raja Dilipa. What he does now, he's thinking, I could not protect the cow of tree. What shall I do? Shall I go back, or shall I do something? His, his guru came in the form of the lion, right? Not guru, sakshat. Cow only creates such situations. She is Kamdhenu, right? Oh, Kamdhenu.